श्रीमद् वाल्मीकि रामायणं अरण्यकाण्डं प्रथमः सर्गः कथां विस्तारयन् वाल्मीकि स्तापसाश्रमालङ्कृतं दण्डकारण्यम् उपश्लोकयति। तत्र स्तापसाः सम्प्राप्तं रामम् आद्यादिना सम्पूज्य प्रणमादिभिस्तोषयन्तः स्वरक्षणमर्थयमानाः प्रशशंसुः। प्रविश्यतु महारण्यं दण्डकारण्यमात्मवान् रामो ददर्श दुर्दश स्तापसाश्रममण्डलम्। कुशचीरपरिक्षिप्तं राम्या लक्ष्म्या समावृतं यथा प्रदीप्तं दुर्दशं गगने सूर्यमण्डलं शरण्यं सर्वभूतानां वसुसंहृष्टाजिरं सदा मृगै बहुभिराकीर्णं पक्षिसङ्घै समावृतं पूजितं चोपनृत्तं च नित्यं नित्यम् अप्सरसाङ्गनैः विशालैरग्निशरणैः श्रुभाण्डैरजिनैः कुश्वैः समिद्भिस्तोयकलशैः फलमूलैश्च शोभितम् आरण्यैश्च महावृक्षैः पुष्यैः स्वादुफलैर्वृतं बलिहोमार्चितं पुण्यं ब्रह्मघोषनिनादितं पुष्पैश्चान्यैः परिक्षिप्तं पद्मिन्या च पद्मया फलमूलशनैर्दान्तैः क्षीरकृष्णजिनाम्बरैः सूर्यवैश्वानराभैश्च पुराणैर्मुनिभिर्युतं पुण्यैश्च नियताहारैः शोभितं परमर्षिभिः तद्ब्रह्म भवनप्रख्यं ब्रह्मघोषनिनादितं ब्रह्मविद्भिर्महाभागैः ब्रह्मनैरुपशोभितं तद्दृष्ट्वा राघव श्रीमान् तापसाश्रममण्डलम् अभ्यगच्छन् महातेजा विज्यं कृत्वा महद्धनुः दिव्यज्ञानोपपन्नास्ते रामं दृष्ट्वा महर्षयः अभिजग्मुस्तदा प्रीता वैदेहीं च यशस्विनीं ओद्यन्तं दृष्ट्वा वै धर्मचारिणीं लक्ष्मणं चैव दृष्ट्वा तु वैदेहीं च यशस्विनीं मङ्गलानि प्रयुञ्जानाः प्रत्युगृह्णन् दृढव्रताः रूपसंहननं लक्ष्मीं सौकुमार्यं सुवेशताम् ददृशुर्विस्मिताकारा रामस्य वनवासिनः वैदेहीं लक्ष्मणं रामं नेत्रैरनिमिषैरिव आश्चर्यभूतान् ददृशुः सर्वे ते वनवासिनः अत्रैनं हि महाभागा सर्वभूतहिते रताः अतिथिं पर्णशालायां राघवं सन्न्यवेशयन् ततो रामस्य सत्कृत्य विधिना पावकोपमाः आजह्नस्ते महाभागाः सलिलं धर्मचारिणः मङ्गलानि प्रयुञ्जानां दा परमया युताः मूलं पुष्पं फलं सर्वम् आश्रमं च महात्मनः निवेदयित्वा धर्मज्ञास्ते तु प्राञ्जलयो ब्रुवन् धर्मपालो जनस्यास्य शरण्यश्च महायशाः
पूजनीयश्च मान्यश्च राजा दण्डधरो गुरुः इन्द्रस्यैव चतुर्भागः प्रजा रक्षति राघवः राजा तस्माद्वरान् भोगान् रम्यान् भुङ्क्ते नमस्कृतः ते वयं भवता रक्षा भवद्विषयवासिनः नगरस्थो वनस्थो वा त्वं नो राजा जनेश्वरः न्यस्त दण्डा वयं राजन् जितक्रोधा जितेन्द्रियाः रक्षणीयास्त्वया शश्वद् गर्भभूतास्तपोधनाः एवमुक्त्वा फलैर्मूलैः पुष्पैरन्यैश्च राघवं वन्यैश्च विविधाहारैः सलक्ष्मणम् अपूजयन् तथान्ये तापसा सिद्धा रामं वैश्वानरोपमाः न्यायवृत्ता यथा न्यायं तर्पयामासुरीश्वरम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे प्रथमः सर्गः।